मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतसु पाठेषु अष्टाध्यायीमाश्रित्य संहितायाम् इत्यस्मिन् अधिकारे यानि सन्धिसूत्राणि वर्तन्ते प्रसिद्धानि तानि सूत्राणि तेषाम् अर्थः च अवलोकितः। अस्मिन् पाठे सिद्धान्तकौमुद्याम् अच्सन्धिप्रकरणे ये विषयाः वर्तन्ते तान् पश्यामः। अत्र इको यणचि इति प्रथमं सूत्रम्। संहितायाम् इति सूत्रम् आसीत् अष्टाध्याय्यां, तत् सूत्रम् अत्र न उल्लिखितं, किन्तु तस्य सूत्रस्य अर्थः स्वीकृतः वृत्तौ। इकः स्थाने, इकः इति षष्ठी, अतः स्थाने इत्यर्थः। यण् इति प्रथमा, सः आदेशः। अचि इति सप्तमी, अतः अचि परे इत्यर्थः लभ्यते। संहितायाम् इति अधिकारो वर्तते, अतः संहितायां विषये इति वृत्तौ लिखितम्। एवञ्च वृत्तिः अस्ति इकः स्थाने यण् स्यात् अचि संहितायां विषये। अत्र विषये इति पदमस्ति। किमर्थं विषये इति पदं योजितम् इति चेत् संहितायाम् इति या सप्तमी सा परसप्तमी न। संहितायां यथा अत्र अचि अचि परे इत्यर्थः उच्यते, तथा संहितायाम् इति सप्तम्याः अर्थो न। संहितायां विषये विषयसप्तमी अस्ति, अर्थात् यदा संहिता इष्टा तदा इकः स्थाने यण् भवति। संहिता परे भवेत् इति अर्थः वक्तुं न शक्यते। संहिता इति काचित् संज्ञा व्याकरणशास्त्रे, अतः संहिता यदा इष्टा तदा इकः स्थाने यण् भवति इत्यर्थः अपेक्षितः। तस्मात् संहितायां विषये इति अत्र पदं योजितमस्ति। उदाहरणं स्वीकृतं सुधी उपास्यः इति स्थिते। सुधीभिः उपास्यः अर्थात् विद्वद्भिः उपास्यः कः परमात्मा भवितुमर्हति। एवञ्च इदम् एकं समस्तं पदं सुधीभिः उपास्यः इति आसीत्। अत्र समासकाले प्रत्ययस्य लोपः भवति। सुधीभिः इत्यत्र भिः इति प्रत्ययः, प्रत्ययस्य लोपः भवति। एवञ्च सुधी उपास्यः इति लिखितमस्ति। सुधी उपास्यः इति स्थिते अत्र अस्माभिः पूर्वम् उदाहरणानि अपि दृष्टानि। इति, अत्र, इत्यत्र एतादृशानि यण् सन्धेः उदाहरणानि दृष्टानि। अत्रापि सुची इति ईकारः वर्तते अन्ते, तस्मात् उकारः अस्ति, अतः ईकारस्य स्थाने यण् वर्णेषु यकारः आदिष्टः भवति। किमर्थं यकारः एव? सः अन्तरतमः अर्थात् सदृशतमः। इकारस्य यकारस्य च उच्चारणस्थानं तालु। एवञ्च स्थानसाम्य ईकारस्य यकारः। तदेव अत्र लिखितं स्थानतः आन्तर्यात् ईकारस्य यकारः।
एवञ्च यकारे आदिष्टे किं रूपं सिद्ध्यति? सुधुय उपास्यः इति जाते। तेन सुधुय उपास्यः इति रूपं सिद्धम्। यदि अत्र योज्यते सुध्युपास्यः इति रूपं भवति। किन्तु अत्र अन्या काचित् चर्चा, अन्यानि कानिचन सूत्राणि अस्मिन् उदाहरणे आनीय चर्च्यन्ते। अतः तानि सूत्राणि पश्यामः। प्रथमं सूत्रमस्ति अनचि च इति। इदं सूत्रम् अष्टमे अध्याये चतुर्थपादे अन्ते वर्तते। तत्र द्वित्वप्रकरणमस्ति। केषाञ्चन वर्णानां द्वित्वम् अर्थात् द्विः उच्चारणं कर्तव्यम् इति विहितमस्ति। तस्मिन् प्रकरणे इदं सूत्रं वर्तते, अनचि च इति। अन् अचि अनचि अर्थात् अत्र नै समासः वर्तते, न अश्वः अनश्वः इतिवत्। अचि अच्वर्णे इति अर्थः। सूत्रस्य कः अर्थः? अत्र यद्यपि सूत्रे एकमेव पदमस्ति अनचि इति, अन्यानि पदानि अन्यस्मात् सूत्रात् अनुवृत्तानि वर्तन्ते। एतस्मात् सूत्रात् पूर्वम् अष्टाध्याय्याम् अचः रहाभ्यां द्वे इति सूत्रमस्ति। अचोरहाभ्यां द्वे, तत्र द्वे इति पदं पठितम्। अतः द्वे इत्यनेन द्विरुच्चारणम् इत्यर्थः प्राप्यते, द्वित्वम् इत्यर्थः। तदेव अत्रापि अनुवर्तते। अतः अनेन सूत्रेणापि द्वित्वं विधीयते इति स्वीक्रियते। तर्हि सूत्रस्य कः अर्थः? प्रवृत्तौ वर्तते अचः अचः परस्य। अचः परस्य इति अचः इति पदम् अस्मिन् सूत्रे नास्ति। पूर्वस्मात् सूत्रात् अचो रहाभ्यां द्वे इत्यत्र अचः इति पदमस्ति, ततः स्वीकृतं वर्तते। अचः परस्य यरः इदमपि अनुवृत्तं पदं, द्वे इत्यपि अनुवृत्तं पदं, वा इत्यपि अनुवृत्तं। अचः परस्य यरः द्वे वास्तः, न तु अचि। एतावदेव अस्मिन् सूत्रे अस्ति। अनचि इत्यस्य कः अर्थः? न तु अचि इत्यर्थः। अन्यानि सर्वाणि पदानि पूर्वस्मात् सूत्रात् स्वीकृतानि वर्तन्ते। कस्मात् सूत्रात् किं पदम् अनुवर्तते इति तत्र व्याख्याने भवन्तः अवलोकयितुं शक्नुवन्ति। बालमनोरमा व्याख्याने अत्रैव द्रष्टुं शक्नुवन्ति। अरोरनासिके अनुनासिको वा इत्यतः यरः षष्ठ्यन्तं वा इति च अनुवर्तते इत्यादि वाक्यानि सन्ति व्याख्याने। ततः परं भवन्तः अवलोकयन्तु। किन्तु सर्वाणि पदानि अत्र अनुवृत्तानि सन्ति। न तु अचि इति यद् उक्तं व्याख्याने तत्तु सूत्रस्थात् पदात् प्राप्तम्। एवञ्च कः अर्थः? अचि परे न, किं न? द्वित्वं न। तर्हि कुत्र द्वित्वं भवति? अचः परस्य यरः, अच्वर्णात् परं विद्यमानस्य यरः द्वित्वं भवति। यत् इदानीम् उदाहरणम् उक्तं सुधुय उपास्यः इति, तत्र सुधुय उपास्यः इति वर्तते। अत्र इदानीम् अस्य सूत्रस्य अन्वयं कुर्मः। अचः परस्य यरः, उकारः, सु इत्यत्र यः उकारः अस्ति सः अच। अचः परस्य यरः, धकारः यः वर्तते सः यर् प्रत्याहारे वर्तते। अतः अयं यर्।
अतः परस्य यरः द्वे वा स्तः अर्थात् द्विः उच्चारणं भवति। कदा भवितुम् अर्हति? न तु अचि, अचि परे न भवति। तर्हि अत्र किं कः वर्णः अस्ति? थकारात् परं वर्तमानः वर्णः यकारः। यकारः अच् न, किन्तु हल्, अतः अच् परे नास्ति। तस्मात् अत्र द्वित्वं भवितुम् अर्हति। एवञ्च द्वित्वं क्रियते चेत् किं रूपं सिद्ध्यति? सु थु थु यु उपास्यः इति रूपं भवेत्। सु धु पुनः धु, द्वित्वं द्विः उच्चारणम्, अतः सु धु थु यु उपास्यः इति रूपं भवेत्। अस्तु, इदानीम् एतं विषयम् आश्रित्य पुनः अत्र काचित् चर्चा अस्ति, तद् वदामि। ततः प्राक् अत्र कश्चन विशेषः, न तु अचि इति पदं प्रयुक्तम्। अचि परे न, द्वित्वं न इत्युक्तम्। अहम् अन्यत् उदाहरणं दर्शयामि। रामात् इत्यस्ति, रामशब्दस्य पञ्चमी विभक्तिः, एकवचनम्। अत्र रामात् आकारः वर्तते, आकारः अच, मकारात् परं विद्यमानः अच, ततः परं यः तकारः अस्ति सः यर्, अतः परस्य यरः, आकारः अच, अतः परस्य यरः द्वे वा स्तः, द्वित्वं भवति। न तु अचि, अचि परे न। इदानीम् अत्र द्वित्वं भवति उत न इति प्रश्नः। अचि परे न इत्युक्तं, किन्तु अन्यः कोऽपि वर्णः अपि नास्ति। अत्र वस्तुतः द्वित्वं भवति। किमर्थं भवति? अचि परे न इत्युक्तं, किन्तु अन्यः वर्णः भवेदेव इति अर्थः अनेन न ज्ञायते। अचिपरे न इत्यनेन हलिपरे भवति इत्यर्थः न। हलिपरेपि भवितुमर्हति, कोऽपि वर्णः नास्ति चेदपि भवितुमर्हति। अतः अनचि च इति सूत्रेण रामात् इत्यत्रापि द्वित्वं भवितुमर्हति, यतः अत्रापि अच्वर्णः परे नास्ति। एवञ्च अचः परस्य यरो द्वे वा स्तः न तु अचि, अचि परे न, एतावानेव अर्थः। अचि परे न इत्यस्य हलिपरे इत्यर्थः न लभ्यते। हलिपरेपि भवति, कोऽपि वर्णः नास्ति चेदपि द्वित्वं भवितुमर्हति। अस्तु, इदानीं सुधुयु उपास्यः इति यत् उदाहरणं दर्शितम्, अत्र द्वित्वं भवति अनचि च इति सूत्रेण इत्युक्तं। किन्तु अत्र केचन प्रश्नाः आक्षिप्ताः कानिचन सूत्राणि आश्रित्य। कः अत्र प्रश्नः इति चिन्तयामः। तत्र एकं सूत्रं वर्तते, स्थानिवत् आदेशः अनल् विधौ। अहं पुनः अत्र उदाहरणं लिखामि तदा। इदानीं यत् उदाहरणमस्ति सु धुयु,
उपास्यः। अत्र पूर्वं किं रूपम् आसीत्? सुधी इति रूपम् आसीत्। पञ्च सुधी उपास्यः इति आसीत्। ईकारस्य स्थाने यकारादेशे सुधूय उपास्यः इति रूपं जातम्। अत्र ईकारस्य स्थाने यकारः आदिष्टः, अतः अयं यकारः आदेशः इति परिगण्यते। अयम् आदेशः। यः अन्यस्य स्थाने भवति सः आदेशः। यस्य स्थाने अयम् आदेशः कृतः, अर्थात् अस्मिन् उदाहरणे ईकारस्य स्थाने यकारादेशः कृतः। एवं यस्य स्थाने आदेशः क्रियते सः स्थानी इति व्यवह्रियते। अस्मिन् उदाहरणे ईकारः स्थानी। अस्तु, एवञ्च स्थानी इति एकं पदम्, आदेशः इति अन्यत् पदम्। यस्य स्थाने आदेशः सः स्थानी। यः आदिश्यते, यः अन्यं निवर्तयति सः आदेशः। अस्मिन् उदाहरणे ईकारः स्थानी, यकारः आदेशः। इदानीम् एकं सूत्रं मया दर्शितं, स्थानिवत् आदेशः इति। आदेशः स्थानिवत् भवति इति सूत्रस्य अर्थः। अत्र आदेशः कः? यकारः। सः स्थानिवत् भवति। स्थानिवत् इत्यस्य कः अर्थः? स्थानिना तुल्यः, स्थानिना सदृशः। गुरुवत् इत्यस्य कः अर्थः? गुरुणा तुल्यः। एवं स्थानिना तुल्यः भवति आदेशः। अर्थात् स्थानिनि सति यत् कार्यं भवति तत् कार्यम् आदेशे कृते अपि भवति। स्थानिनि सति यत् कार्यं न प्राप्यते तत् कार्यम् आदेशे कृते अपि न प्राप्यते इति अस्य अर्थः। स्थानिवत् आदेशः इत्यस्य स्थानिना तुल्यः भवति आदेशः। स्थानी कः? ईकारः। ईकारेण तुल्यः, स्थानिना तुल्यः आदेशः कः? यकारः। अर्थात् स्थानिनि सति यत् कार्यं भवितुमर्हति तत् कार्यम् आदेशे कृते अपि भवति। स्थानिनि सति यत् कार्यं न भवति तत् कार्यम् आदेशे कृते अपि न भवति। इदानीं यत् सूत्रम् अस्माभिः दृष्टम्, अनचिच इति। अनचिच इति सूत्रेण, अनचिच इति सूत्रं कदा न प्रवर्तते? अचि परे न प्रवर्तते। अत्र यकारः कस्य स्थाने आदिष्टः? ईकारस्य स्थाने। ईकारः अच। एवञ्च स्थानिनि सति, ईकारे सति, ईकारः अस्ति चेत् इत्यर्थः। ईकारे सति यत् कार्यं न प्राप्यते। किं कार्यं न प्राप्यते? द्वित्वं न प्राप्यते। किमर्थम्? यदि ईकारः अस्ति, अच् वर्णः परे अस्ति इति कारणात्
द्वित्वस्य सूत्रम् अनचिच इति न प्रवर्तते। एवञ्च स्थानिनि सति यत् कार्यं न प्रवर्तते द्वित्वं तत् आदेशे कृते अपि न प्रवर्तते। अर्थात् यकारादेशे कृते अपि अनचिच इति सूत्रेण द्वित्वं भवितुं नार्हति इति इदानीं प्रश्नः। अस्तु, स्थानिवत् आदेशः इति आश्रित्य इदम् उच्यमानम् अस्ति। आदेशः स्थानिवत् भवति, स्थानिनि सति द्वित्वं न प्राप्यते, अतः आदेशे कृते अपि द्वित्वं न प्राप्यते इति स्थिते तस्मिन्नेव सूत्रे स्थानिवत् आदेशः इतोपि एकं पदमस्ति अनल्विधौ इति। इदानीं मया यः अर्थः उक्तः सः स्थानिवत् आदेशः इत्यनयोः पदयोः एव। इदानीं तृतीयं पदम् अस्ति अनल्विधौ इति। अनल्विधौ इति पदं स्थानिवत् आदेशः इत्यस्य बाधकमस्ति। आदेशः स्थानिवत् भवति इति उक्तं, कदाचित् आदेशः स्थानिवत् न भवति। आदेशः स्थानिवत् भवति इति सामान्यः नियमः। कदाचित् आदेशः स्थानिवत् न भवति। कदा न भवति? न अल्विधौ, अनल्विधौ। अल्विधौ आदेशः स्थानिवत् न भवति इति अन्तिमपदस्य अर्थः। अल्विधौ इति अस्ति, न अल्विधौ। अल्विधौ न, अर्थात अल्विधिः चेत् स्थानिवत् न भवति। अर्थात अत्र स्थानिना तुल्यः आदेशः इति वक्तव्यं नास्ति। अल्विधिः चेत् आदेशः स्थानिना तुल्यः इति वक्तव्यं नास्ति। तदा द्वित्वं कर्तुं शक्यते। स्थानिना तुल्यः आदेशः न चेत् तदा द्वित्वं भवितुम् अर्हति। एवञ्च इदानीं प्रश्नः, अल्विधिः इति पदस्य कः अर्थः? अल्विधिः भवति, अल्विधिः अयं, कः अल्विधिः इति द्रष्टव्यम्। अल्विधित्वम् अस्ति उत न इति चिन्तनीयं चेत् प्रथमम् अल्विधिः इति पदस्य कः अर्थः इति ज्ञातव्यम्। यदि अल्विधिः इति निश्चीयते तर्हि स्थानिवद्भावः न भवति, तदा द्वित्वं शक्यते। एवञ्च अल्विधिः इत्यस्य कः अर्थः? अलः विधिः, सामान्यतः मया उच्यते अलः विधिः अल्विधिः इति उच्यते चेत् अल् सम्बद्धः विधिः अल्विधिः भवति। विधिः इत्यस्य सूत्रं किमपि, येन सूत्रेण किमपि कार्यं विधीयते तत् इति स्वीकुर्मः चेत्, यदि तत् कार्यम् अलाश्रितमस्ति, अलाश्रितः विधिः, यत् कार्यं विधीयते तत् कार्यं यदि अलम् आश्रित्य विधीयते, अल् इत्यनेन सर्वेपि वर्णाः अकारादारभ्य हल् पर्यन्तं सर्वे वर्णाः, एवञ्च अलाश्रयः विधिः, यत् कार्यं विहितं तत् कार्यं यदि अलम् अर्थात् सर्वान् यं कमपि वर्णम् अलम् आश्रित्य वर्तते तर्हि सः विधिः अल् विधिः भवति। सम्प्रति वयं कस्य सूत्रस्य विषये चिन्तनं कुर्वन्तः स्मः? द्वित्वं भवति उत न इत्ययं प्रश्नः अस्माकम्। एवञ्च द्वित्वं, द्वित्वविधायकं सूत्रमस्ति अनचिच इति। एवञ्च अत्र द्वित्वम् इति किञ्चित्, द्वित्वम् इति विधिः, अयं विधिः अलाश्रितः वर्तते उत न इति चिन्तनीयम्। अर्थात् वर्णमाश्रित्य द्वित्वं विधीयते उत न। अत्र
अनचि इति पदमस्ति, अचि परे न भवति इत्युक्तम्। एवञ्च द्वित्वविधायकं यत् सूत्रमस्ति तत् वर्णं निमित्तीकृत्य प्रवर्तते। अच् वर्णः अस्ति चेत् न भवति, अच् वर्णः नास्ति चेत् भवति इत्येवम् अत्र अचं निमित्तीकृत्य इदं सूत्रं प्रवर्तते। अच अलुषु अन्तर्भवति। एवञ्च द्वित्वविधिः यद्वर्तते, यः वर्तते सः अलाश्रयः विधिः, अर्थात् अलम् आश्रित्य वर्णम् आश्रित्य प्रवर्तमानः विधिः। अतः अनचि च इति अल् विधिः भवति। अनचि च इति यः द्वित्व इत्यनेन यद् द्वित्वं विधीयते इदानीम् अयं द्वित्वविधिः अल् विधिः, अलम् आश्रित्य प्रवर्तते। अल् विधौ न किं न अल् विधौ स्थानिवद्भावः भवितुं नार्हति। एवञ्च यदि स्थानिवद्भावः नास्ति तर्हि द्वित्वं भवितुम् अर्हति। अस्तु, एवञ्च किम् उक्तं? स्थानिवत् आदेशः इत्युक्तम्। आदेशः स्थानिवत् भवति। स्थानिवत् भवति चेत् आदेशः यकारः, स्थानी ईकारः, स्थानिवत् इति आदेशः भवति, तर्हि ईकारे सति यत् कार्यं न प्रवर्तते, अनचि च इति द्वित्वं न प्रवर्तते, तत् कार्यम् अर्थात् द्वित्वम् आदेशे कृते अपि न प्रवर्तते इति स्थानिवत् आदेशः इत्यस्य अर्थः। तस्य बाधकं पदं तस्मिन्नेव सूत्रे अस्ति अनल् विधौ इति। अल् विधौ न अल् विधौ स्थानिवद्भावः भवितुम् अर्हति, भवितुं नार्हति। एवञ्च अल् विधिः उत न इति प्रश्नः। द्वित्वविधिः अल् विधिरेव। कथम् अल् विधिः? अच्वर्णम् आश्रित्य द्वित्वं विधीयते। अतः अयम् अलाश्रयः विधिः। अलाश्रयः विधिः इति कारणात् द्वित्वे कर्तव्ये स्थानिवद्भावः न भवति। स्थानिवद्भावः नास्ति चेत् द्वित्वं कर्तुं शक्यते। तदा सु छु छु यु उपास्यः इति रूपं सिद्ध्यति। अल् विधौ इत्यत्र सूत्रं दृष्ट्वा अस्माभिः निर्णेतव्यम्। अल् विधिः उत न इति। सूत्रे निमित्तं किम् अस्ति इति। इति इदानीम् अस्मिन् सूत्रे अनचि च इत्यस्मिन् सूत्रे अच् निमित्तम् अस्ति। एवञ्च अच् इति अचम् अनचि इति स्पष्टतया अत्र अचं निमित्तीकृत्य द्वित्वं प्रवर्तते इत्यतः द्वित्वविधिः अल् विधिः इति वक्तुं शक्यते। कदाचित् यकारः निमित्तम् इति यदि सूत्रे उच्यते तर्हि यकारः अल् न, य इति कश्चन समुदायः, यु प्लस् अ, अयं समुदायः अल् इति वक्तुं न शक्यते। केवलं यु इति यु केवलं हल् वर्णे परे इति उक्तं चेत् अल् विधिः भवति। अथवा अकारे परे अथवा किमपि अकारम् आश्रित्य उच्यते चेत् अल् विधिः भवितुम् अर्हति। किन्तु यकारं समुदायम् आश्रित्य किमपि कार्यं विधीयते चेत् तदा अल् विधिः इति वक्तुं न शक्यते। यतः अत्र समुदायः कश्चन आश्रितः, न तु कश्चन वर्णः। अतः अल् विधिः इति कः भवितुम् अर्हति इति कञ्चन वर्णमाश्रित्य किमपि विधीयते तर्हि अल् विधिः भवति। समुदायमाश्रित्य वर्णसमुदायमाश्रित्य यदि किमपि कार्यं विधीयते तर्हि अल् विधिः इति वक्तुं न शक्यते। एवञ्च अल् विधिः उत न इति सूत्रस्य अर्थं दृष्ट्वा एव अस्माभिः निश्चेतव्यं भवति। वर्णः आश्रितः उत न इति सूत्रार्थम् अवलोक्य
निर्णयः कर्तव्यः भवति। अस्तु, इदानीम् एवञ्च किं जातं, स्थानिवत् आदेशः अनल्विधौ इति उक्तत्वात् अत्र स्थानिवत् भावः नास्ति अनल्विधौ इति निषेधात्, एवञ्च द्वित्वं भवितुमर्हति इति प्राप्तम्। इत्येवं प्राप्ते स्थानिवत् आदेशः अनल्विधौ इत्यस्य अपि बाधकं किमपि सूत्रमस्ति। अर्थात् अनल्विधौ इति यत् पदम् उक्तम्, तत्र क्रमशः पश्यन्तः गच्छन्तु, अन्यथा भ्रमः भवति। आदौ किमस्ति, स्थानिवत् आदेशः इति इदं सामान्यम्। आदेशः स्थानिवत् भवति इति सामान्यः नियमः। ततः परम् एतस्य बाधकम् आसीत् तस्मिन्नेव सूत्रे अनल्विधौ इति। एवञ्च अल्विधौ न स्थानिवत् न इत्युक्तम्। अल्विधौ स्थानिवत् न इति उक्तम्। अहम् अन्यदेकम् उदाहरणं दर्शयामि, तदा इतोपि स्पष्टं भवेत्। तत्र रामाय इति रूपमस्ति। रामशब्दस्य चतुर्थी विभक्तिः एकवचनं, रामाय। तत्र वस्तुतः किम् आसीत्, राम चतुर्थी विभक्तेः एकवचनप्रत्ययः ङे इत्यस्ति। अत्र ङेः यः इति किञ्चित् सूत्रं वर्तते। तेन सूत्रेण यकारः आदिश्यते। इदानीम् अन्यत् किमपि सूत्रमस्ति। तस्मिन् सूत्रे तत्र सुपि परे दीर्घः विधीयते। सुपि, सुप् नाम तत्र सर्वे प्रत्ययाः, सु औ इत्यादि प्रत्ययाः सन्ति। ते सर्वेपि प्रत्ययाः सुप् इति पदेन कथ्यन्ते। तेषु प्रत्ययेषु अयं ङे इत्यः प्रत्ययः अस्ति, सः प्रत्ययः अपि अन्तर्भवति। रामः, रामौ, रामाः इति वदामः चेत् रामः इत्यत्र एकः प्रत्ययः अस्ति, रामौ इत्यत्र कश्चन प्रत्ययः अस्ति, रामाः इत्यत्र कश्चन प्रत्ययः अस्ति। एवं सर्वत्रापि एकवचने, द्विवचने, बहुवचने, प्रथमाविभक्तौ, द्वितीयाविभक्तौ सर्वत्रापि एकैकः प्रत्ययः अस्ति। अयं ङे इति चतुर्थी एकवचने, चतुर्थी विभक्तेः एकवचने विद्यमानः प्रत्ययः। ते सर्वेपि प्रत्ययाः सुप् इति पदेन कथ्यन्ते। तत्र सुप्रत्यये परतः दीर्घः भवति इति किमपि सूत्रमस्ति। तत् सूत्रं किम् इति चिन्ता मास्तु। सुप्रत्यये परतः दीर्घः भवति इति उच्यते। तदा रामाय इति दीर्घः भवति चेत् रूपम् इष्टं सिद्ध्यति। इदानीं कः प्रश्नः भवति, अयं यः आदेशः कृतः यकारः, य इत्येव आदेशः, अयम् आदेशः इदानीं ङे इति प्रत्यये सुप्त्वम् अस्ति। ङे इति सुप्रत्ययः, अतः तस्मिन् सुप्त्वम् इति धर्मः वर्तते। मनुष्यः चेत् मनुष्यत्वं भवति, एवं सुप्रत्ययः चेत् सुप्त्वं भवति। एवमेव तस्य स्थाने य इति आदेशः कृतः। य इति आदेशे सुप्त्वम् अस्ति उत न इति प्रश्नः। किमर्थम्? यदि सुप्त्वं नास्ति तर्हि दीर्घः कर्तुं न शक्यते। रामाय इति दीर्घं भवेत्, दीर्घः भवेत्।
दीर्घः कर्तव्यः चेत् अस्मिन् आदेशे सुप्त्वं भवेदेव। यदि सुप्त्वं नास्ति तर्हि दीर्घः कर्तुं न शक्यते। अतः सुप्त्वं वर्तते उत न इति प्रश्नः। तदा इदमेव सूत्रं प्रवर्तते, स्थानिवत् आदेशः। अयं यः आदेशः अस्ति य इति समुदायः, य इति आदेशः, अयम् आदेशः स्थानिवत् भवति, स्थानिना तुल्यः भवति। अर्थात् स्थानिनि विद्यमानं सुप्त्वम् अत्रापि वक्तुं शक्यते। एवञ्च य इति आदेशे अपि सुप्त्वम् अस्ति इति स्वीकृत्य दीर्घः क्रियते, रामाय इति रूपं सिद्ध्यति। अत्र सुप्त्वम् इति यः धर्मः, सः धर्मः अलाश्रयः धर्मः न, प्रत्यये विद्यमानः कश्चन धर्मः। अच्त्वम् इति वदामि चेत् सः धर्मः अलाश्रयः धर्मः भवति, अर्थात् वर्णे विद्यमानः। एवं हल्त्वम् इति वदामि चेत् सः वर्णे विद्यमानः धर्मः। सुप्त्वम् इति यः धर्मः सः प्रत्यये विद्यमानः धर्मः। अतः प्रत्यये विद्यमानं धर्ममाश्रित्य यदा कार्यं क्रियते तदा स्थानिवत् आदेशः भवितुमर्हति। अल्विथौ इति निषेधः कर्तुं न शक्यते। किमर्थं? सुप्त्वम् इति अलाश्रयः धर्मः न। अतः सुप्त्वमाश्रित्य यत् कार्यं प्रवर्तते तत् अल्विथिः इति वक्तुं न शक्यते। किन्तु इदानीं यद् उदाहरणं दृष्टम् अस्माभिः अनचिच इति, तत्र तु अच्त्वम् आश्रित्य अचि न इत्युक्तं। किन्तु अच्त्वं तत्र निमित्तत्वेन वर्तते। अच्त्वं तु वर्णे विद्यमानः कश्चन धर्मः। अतः अनचिच इति द्वित्वविधिः अल्विथिर्भवति। अस्तु च अयं सामान्यः भेदः अल्विथिः नल्विथिः इत्यनयोः। इदानीं किं जातं? स्थानिवत् आदेशः इति सामान्यनियमः, अनल्विथौ इति बाधकम्। अल्विथौ स्थानिवद्भावः न इत्युक्तम्। एतस्यापि बाधकं किञ्चित् सूत्रम् अस्ति। अल्विथौ स्थानिवद्भावः नास्ति इत्युक्तं, किन्तु कदाचित् अल्विथौ अपि स्थानिवद्भावः भवितुमर्हति। एवञ्च अल्विथौ न इति इत्यस्यापि बाधकम् अस्ति। कदाचित् अल्विथौ अपि स्थानिवद्भावः भवितुमर्हति। कुत्र भवितुमर्हति इति चेत् अन्यदेकं सूत्रं तत्रैव कौमुद्यामस्ति, ततः परं पश्यामः। किन्तु सूत्रं वर्तते अचः परस्मिन् पूर्वविधौ। अचः परस्मिन् पूर्वविधौ इति अग्रिमं सूत्रम्। कौमुद्यामपि अस्ति, अष्टाध्याय्यामपि अग्रिमं सूत्रं स्थानिवदादेशः नल्विधौ ततः अग्रे एव अतः परस्मिन् पूर्वविधौ इत्यस्ति। कः अर्थः अस्य इति चेत् परनिमित्तः अजादेशः स्थानिवत् भवति। अत्र साक्षात् अस्मिन् उदाहरणे अन्वयं कुर्मः, तदा सूत्रार्थः स्पष्टः भवति। परनिमित्तः अजादेशः। आदेशः कः? यकारः अत्र आदिष्टः। अयम् आदेशः परनिमित्तः वा? अर्थात् परे विद्यमानं वर्णं निमित्तीकृत्य आगतो वा? केन सूत्रेण यकारः आगतः? इकः यण् अचि इति सूत्रेण। तत्र अचि इति पदमासीत्, अर्थात् अचि परे इकः यण् भवति इति। एवञ्च अच्वर्णः परे भवेत्, तदा एव इकः यण् भवितुमर्हति। अतः अयं यः आदेशः अस्ति यकारादेशः, सः परनिमित्तः
किमर्थम् अच्वर्णः परे चेदेव इकारस्य यण् भवितुमर्हति। अतः निमित्तभूतः अच् परे भवेत्। अतः परनिमित्तः अयम् अजादेशः। अजादेशः इति किमर्थम् उक्तम्? अजः स्थाने खलु आदेशः, ईकारस्य स्थाने आदेशः। ईकारः अच्, ईकारः अच्, अचः स्थाने अयम् आदेशः। अतः अयं यकारः अजादेशः इति वक्तुं शक्यते। अजादेशः। ईकारस्य स्थाने यकारः आगतः, अतः अयम् अजादेशः, अचः स्थाने कृतः आदेशः। अजादेशः अयं कीदृशः अजादेशः? परनिमित्तः, परे विद्यमानम् अचम् आश्रित्य प्रवृत्तः अयम् अजादेशः। परनिमित्तः अजादेशः। अस्मिन् उदाहरणे यकारः सः स्थानिवत् भवति। इतोपि न समाप्तम्, इतोपि कश्चन अंशः अस्ति अत्र। एतावदेव न, अजादेशः अचः स्थाने आदेशः भवेत्, सः आदेशः परनिमित्तः भवेत्, पुनश्च स्थानीभूतात् अचः। इदानीं स्थानी कः? ईकारः इति लिखितमस्ति अत्र, सः अच् इत्यपि उक्तम्। अत्र लिखामि, स्थानी सः अच् इत्यपि उक्तम्, ईकारः अच्। स्थानीभूतात् अचः पूर्वं कः वर्णः अस्ति? ईकारात् पूर्वं विद्यमानः वर्णः धकारः। स्थानीभूतात् अचः पूर्वत्वेन दृष्टः वर्णः कः? धकारः। तस्य स्थाने, धकारस्य स्थाने किमपि कार्यं प्राप्तं चेत्, स्थानीभूतात् अचः पूर्वत्वेन दृष्टस्य स्थाने किमपि कार्यं प्राप्तं चेत् किं भवति? अयं यः अजादेशः वर्तते सः स्थानिवत् भवति। एवञ्च अत्र पश्यन्तु के अंशाः, कंडीशन्स् किं किम् अस्ति इति चेत्, प्रथमम् अजादेशः, अयम् आदेशः अजादेशः भवेत्, अर्थात् अचः स्थाने भवेत्। आदेशाः हलः स्थाने अपि भवितुमर्हन्ति, किन्तु स्थानिवद्भावविषये अजादेशः भवेत्, अर्थात् अचः स्थाने एव आदेशः कृतः भवेत्। इदम् एकम्। पुनः सः अजादेशः परनिमित्तः भवेत्, अर्थात् अग्रे विद्यमानं कमपि निमित्तीकृत्य प्रवृत्तः भवेत्। अस्मिन् उदाहरणे इको एणचि इत्यत्र अचि इति सप्तम्यन्तं पदमस्ति, अतः अचं निमित्तीकृत्य, परे विद्यमानम् अचं निमित्तीकृत्य अयम् आदेशः प्रवृत्तः, अतः अयम् आदेशः परनिमित्तः अपि अस्ति। एवञ्च अजादेशः इत्येकं, परनिमित्तः इति द्वितीयं। तृतीयं किं? स्थानीभूतादचः पूर्वत्वेन दृष्टस्य, स्थानीकः ईकारः सः अच्, स्थानीभूतादचः पूर्वः, पूर्वः कः अस्ति? धकारः। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये, दृष्टः धकारः, तस्य स्थाने अत्र इदानीं द्वित्वं प्राप्तं, तस्यैव द्विरुच्चारणं प्राप्तं, पूर्वत्वेन दृष्टस्य द्वित्वं प्राप्तम्। अतः पूर्वत्वेन दृष्टस्य वर्णस्य किं? पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये किं भवति? अयम् अजादेशः स्थानिवत् भवति।
पूर्वत्वेन इति एतावदेव लिखामि। सम्पूर्णं वाक्यं वृत्तौ अस्ति। एवञ्च अत्र अंशत्रयमस्ति। स्थानिवद्भावः भवेत् चेत् अंशत्रयम्। अजादेशः भवेत्, सः परनिमित्तः भवेत्, स्थानिभूतादचः पूर्वत्वेन दृष्टस्य किमपि कार्यं विहितं भवेत्। यद्येवमस्ति तर्हि अल्विधिः चेदपि स्थानिवद्भावः भवितुमर्हति। इदानीम् अनचिच इति द्वित्वविधिः अल्विधिः इति अस्माभिः निर्णीतम्। किन्तु अत्र स्थानिभूतादचः पूर्वं विद्यमानस्य धकारस्य द्वित्वं क्रियमाणमस्ति। अयं यः अजादेशः वर्तते यकारः, सः परनिमित्तः अपि वर्तते। अतः अयम् अजादेशः यकारः स्थानिवद् भवति, स्थानिना तुल्यः भवति। अर्थात् स्थानिनि सति, ईकारे सति यत् कार्यं न प्रवर्तते, अनचिच इति द्वित्वं न प्रवर्तते, तत् कार्यं यकारादेशे कृते अपि न प्रवर्तते। अतः द्वित्वं न भवितुमर्हति इति पुनः आक्षेपः। अतः परस्मिन् पूर्वविधौ इति सूत्रम् आश्रित्य इदं सूत्रम् अल्विधौ इति यत् पदमस्ति पूर्वस्मिन् सूत्रे तस्य बाधकम्। अल्विधौ अपि स्थानिवद्भावः भवितुमर्हति। क्वचित् एतादृश नियमाः उक्ताः, तद्यदि अस्ति तर्हि स्थानिवद्भावः भवितुमर्हति इति अतः परस्मिन् पूर्वविधौ इत्यनेन उक्तम्। अस्तु, इदानीम् इतोप्येकं सूत्रमस्ति। तत् सूत्रम् अतः परस्मिन् पूर्वविधौ इत्यस्य बाधकम्। न पदान्त इति आरभ्यते सिद्धान्तकौमुद्यां, ततः अग्रे एव अस्ति। सम्पूर्णं सूत्रं पश्यामः। न पदान्त द्विरुवचन वरे यलोप स्वर सवर्ण अनुस्वार दीर्घ जश चर्विधिषु इति अग्रिमं सूत्रम्। तेन सूत्रेण न पदान्त इति सूत्रम् अतः परस्मिन् पूर्वविधौ इत्यस्य बाधकम्। अर्थात् अतः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः भवति क्वचित् इत्युक्तम्। तत्रापि केषुचित् उदाहरणेषु स्थानिवद्भावः न भवति इति अनेन सूत्रेण उच्यते। कुत्र कुत्र न भवति इति अत्र सर्वेषाम् उल्लेखः एव वर्तते। न पदान्त द्विरुवचन वरे यलोप स्वर सवर्ण अनुस्वार दीर्घ जश् चर्विधिषु एतेषु विधिषु स्थानिवद्भावः न भवति इत्युक्तम्। अत्र बहूनि पदानि सन्ति, तद्विषये चिन्ता मास्तु। इदानीम् अस्माभिः केवलम् एकं पदं स्वीक्रियते। द्विर्वचन इति पदमस्ति। द्विर्वचने, द्विर्वचनं नाम द्वित्वं, द्विः वचनं, द्विर्वचनं द्वित्वं। द्वित्वे कर्तव्ये स्थानिवद्भावः न भवति। इदानीम् अस्माभिः किं कर्तुम् इष्टम्? अनचिच इति सूत्रेण द्वित्वं कर्तुम् इष्टम्। सुधुधुयु इति धकारस्य द्वित्वं कर्तुम् इष्टम्। द्विर्वचने कर्तव्ये स्थानिवद्भावः भवति इति पूर्वेण उक्तम्। अतः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः प्राप्तः। किन्तु न पदान्तद्विर्वचन इति सूत्रेण द्विर्वचने कर्तव्ये स्थानिवद्भावः नास्ति इत्युच्यते। अतः अस्मिन् उदाहरणे स्थानिवद्भावः न भवति। किमर्थं न भवति? द्विर्वचनम् इदं। द्विर्वचने कर्तव्ये स्थानिवद्भावः नास्ति। अतः ईकारे सति यत् कार्यं न प्रवर्तते तत् इदानीमपि न आदेशे कृते अपि न प्रवर्तते इति वक्तुं न शक्यते। किमर्थं? स्थानिवद्भावः नास्ति। एवञ्च सुधुयु उपास्यः इत्यत्र धकारस्य द्वित्वं भवितुमर्हति। तदा सुधुधुयु उपास्यः इति रूपं सिद्धम्।
इति एतावान् अंशः। यद्यपि अस्माभिः आदौ एव लिखितमासीत् सु थु थु यु उपास्यः इति, किन्तु एवं द्वित्वं कर्तुं तत्र अन्ये बहवः विषयाः पाणिनिना उक्ताः, ते सर्वेपि अस्मिन्नेव उदाहरणे कौमुद्याम् आनीताः। विशेषे अयं स्थानिवद्भावविषयः। स्थानिवद्भावविषये एतानि त्रीणि सूत्राणि अष्टाध्याय्यां वर्तन्ते, अन्यानि सूत्राणि न सन्ति। सर्वाणि सूत्राणि एकत्रैव आनीतानि, तेन अत्र स्थानिवद्भावसम्बद्धः विचारः स्पष्टः भवतु इति। एवञ्च स्थानिवत् आदेशः इति सामान्यनियमः, आदेशः स्थानिवत् भवति इति। तस्य बाधकं पदं तत्रैव आसीत् अनल्विथौ इति। अल्विथौ न, अल्विथौ स्थानिवद्भावः न इत्युक्तं। तस्य बाधकं सूत्रमस्ति अजः परस्मिन् पूर्वविधौ इति। अजादेशः यदि परनिमित्तः पुनः स्थानिभूतादचः पूर्वत्वेन दृष्टस्य कार्यं क्रियते चेत् अजादेशः स्थानिवत् भवति इति तेन सूत्रेण उक्तं। तस्य बाधकं सूत्रं नपदान्त इति। तत्र द्विर्वचनविधौ स्थानिवद्भावः नास्ति इत्युक्तम्, अतः अत्रापि स्थानिवद्भावः नास्ति, ततः द्वित्वं सिद्ध्यति। सु थु थु यु उपास्यः इति रूपं सिद्धम्। इतः परं किं भवति इति पश्यामः। इदं स्पष्टं वा? अत्र पुनः अहं कौमुदीं दर्शयिष्यामि। अयं कश्चन प्रधानः विषयः स्थानिवद्भावः इति व्याकरणे। Can you please explain पूर्वत्वेन इति कश्चन प्रश्नः पृष्टः। अत्र सूत्रस्य वृत्तौ, वृत्तिं पुनः कौमुद्यां पठामः, किन्तु वृत्तौ किम् अस्ति इति चेत् स्थानिभूतात् अचः पूर्वत्वेन। स्थानिभूतः अच, अस्मिन् उदाहरणे कः? ईकारः। तस्मात् पूर्वत्वेन दृष्टस्य विधौ, तस्मात् पूर्वत्वेन दृष्टः कः? अस्मिन् उदाहरणे तत्र धकारः भवितुमर्हति, यतः ईकारात् पूर्वमेव धकारः अस्ति। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये, पूर्वत्वेन दृष्टस्य धकारस्य तद्वित्वं क्रियते अनचि च इत्यनेन। अतः तादृशविधौ कर्तव्ये। स्थानिभूतात् अचः पूर्वत्वेन, परत्वेन इति वक्तुं शक्यते, तथा नास्ति। पूर्वं परं द्वयमस्ति। पूर्वत्वेन, ईकारात् पूर्वं केचन वर्णाः सन्ति, परं केचन वर्णाः सन्ति। अतः पूर्वत्वेन दृष्टः कः? धकारः। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये, दृष्टस्य धकारस्य अनचि च इत्यनेन द्वित्वं प्राप्तम्। अतः अनचि च इति विधिः पूर्वत्वेन दृष्टस्य धकारस्य स्थाने क्रियमाणः विधिः। अस्तु, अतः तत् सम्पूर्णं स्वीकरणीयं, न केवलं पूर्वत्वेन इति। स्थानिभूतात् अचः पूर्वत्वेन इति, तत् प्रधानं। मया केवलम् एकं पदं लिखितं, किन्तु सम्पूर्णं स्वीकरणीयं भवति। अस्तु, यदि इदम् उदाहरणं स्पष्टं, वयं पुनः कौमुदीं पश्यामः। यदा निवारयामि। इदानीं तत्र सूत्रमासीत् स्थानिवत् आदेशः अनल्विधौ इति। स्थानिवत् आदेशः अनल्विधौ इति वर्तते। आदेशः स्थानिवत् स्यात्, अयं सामान्यनियमः। तस्य बाधकमस्ति न तु स्थान्यलाश्रयविधौ इति लिखितम्। स्थानिभूतः यः अल, तदाश्रय स्थान्यलाश्रय विधौ। अत्र अनचि च इति विधिः, द्वित्वविधिः। यकारस्य स्थानिभूतः यः ईकारः, तम् आश्रित्य प्रवर्तते। अतः अनचि च इति अत्र अच्चस्य द्वित्वं न भवति। अतः स्थान्यलाश्रयः
स्थान्यलाश्रयः विधिः भवति। स्थान्यलाश्रयः विधिः चेत् स्थानिवद्भावः नास्ति इत्युक्तं, न तु स्थान्यलाश्रय विधौ। अनेन किं जातम्? अनेन इति उच्यते। अनेन इह, इह नाम सूथुयु उपास्यः इत्यत्र इह यकारस्य स्थानिवद्भावेन अच्त्वम् आश्रित्य, यकारस्य स्थानिवद्भावेन, स्थानि इकारः, स्थानिवत् इति कथनेन ईकारे अच्त्वं वर्तते, तदच्त्वं यकारेऽपि स्वीक्रियते। अतः स्थानिवद्भावेन अच्त्वम् आश्रित्य अनचि इति, अनचि च इति द्वित्व निषेधः न शङ्क्यः। एवं शङ्का न कर्तव्या, द्वित्वं न भवति इति अच्त्वम् आश्रित्य, स्थानिवत् स्थानिना तुल्यः इति स्थानिवद्भावेन अच्त्वम् आश्रित्य द्वित्वं न भवति इति शङ्का न कर्तव्या। किमर्थं न कर्तव्या इति चेत् अनल्विधौ इति तन्निषेधः। तस्मिन्नेव सूत्रे अनल्विधौ इति पदं वर्तते। अनचि च इति द्वित्वविधिः अल् विधिः, अतः अल् विधौ स्थानिवद्भावः नास्ति। इत्येवं स्थिते अग्रिमं सूत्रम् अचः परस्मिन् पूर्वविधौ अल्विध्यर्थम् इदम् इति लिखितम्। अर्थात् अत्र अनल्विधौ, अल्विधौ न इत्युक्तम्, अल्विधौ अपि कदाचित् भवति इति वक्तुम् इदं सूत्रम्। अतः अल्विध्यर्थम् इदं सूत्रम्। कः अर्थः अस्य सूत्रस्य? परनिमित्तः अजादेशः, परनिमित्तः अजादेशः। उदाहरणं मया दर्शितं। यकारः यः सः परनिमित्तः। इको एणचि इत्यनेन यकारः विधीयते, अतः अचम् आश्रित्य, परे विद्यमानम् अचम् आश्रित्य यकारः भवति, अतः परनिमित्तः। पुनः अयम् अजादेशः, ईकारस्य स्थाने कृतः आदेशः। परनिमित्तः अजादेशः स्थानिवत् भवति, स्थानिना तुल्यः भवति। कदा? इतोपि कश्चन अंशः अस्ति। स्थानिभूतादचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। स्थानीभूतः कः इति मया दर्शितम्, ईकारः। तस्मात् पूर्वत्वेन विद्यमानः ठकारः, तस्य तत्सम्बन्धी विधिः वर्तते द्वित्वं। तादृशद्वित्वे कर्तव्ये अयम् अजादेशः अर्थात् यकारः स्थानिवद् भवति। अर्थात् अच्त्वमाश्रित्य अत्र द्वित्वं कर्तुं न शक्यते इति। एवञ्च अनेन सूत्रेण यणः अस्मिन् उदाहरणे यकारस्य स्थानिवद्भावे प्राप्ते, स्थानिवद्भावेन अच्त्वे आश्रिते द्वित्वं न प्राप्तम्। एवं स्थिते अग्रिमं सूत्रम् न पदान्त दुर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घ जष्टर्विधिषु पदस्य चरमावयवः। इदं पदान्त इत्यस्य अर्थः। तस्य उदाहरणम् अग्रे पश्यामः, तद्विषये चिन्ता मास्तु। पदान्त इत्यस्य विवरणं पदस्य चरमावयवः इति। दुर्वचनादौ च कर्तव्ये इति द्वितीयः अंशः। दुर्वचनम् इति आदौ अस्ति। आदिपदेन, दुर्वचनादौ आदिपदेन वरे यलोप इत्यादीनां ग्रहणं। दुर्वचनादौ च कर्तव्ये परनिमित्तः अजादेशः। परनिमित्तः अजादेशः कः? यकारः। परनिमित्तः अजादेशः न स्थानिवत्। अयं यकारः स्थानिवत् इति वक्तुं न शक्यते। यदि स्थानिवद्भावः नास्ति तर्हि अत्र द्वित्वं भवितुम् अर्हति इति।
अत्र न दृश्यते, प्रायः पुस्तके प्रिंट गतमस्ति। तत्र एवञ्च इति स्थानिवद्भावनिषेधः इति पङ्क्तिरस्ति अत्र, तत् न दृश्यते। एवञ्च स्थानिवद्भावः निषिध्यते, अतः द्वित्वं भवितुमर्हति। अस्तु, द्विरुवचन इति पदस्य कः अर्थः, द्विरुवचनम् इत्यस्य कः अर्थः इति प्रश्नः अस्ति। द्विरुवचनं नाम वचनम् उच्चारणम् इत्यर्थः, द्विः उच्चारणम् अर्थात् द्वित्वम् इत्येव। एवञ्च द्वित्वविधौ इत्यर्थः भवति। अनचि च इति द्वित्वविधिरस्ति। अस्तु, अत्र व्याख्याने सर्वेषामपि उदाहरणं वर्तते, किन्तु सर्वम् इदानीं न वदामि, कष्टं भवेत्। सर्वेषां नाम अत्र द्विर्वचन, वरे, यलोप, स्वर, सवर्ण, अनुस्वार एतानि पदानि यानि उपयुक्तानि, सर्वेषामपि एकैकम् उदाहरणं बालमनोरमायां लिखितमस्ति। सर्वेषां विवरणं चेत् तत्र कष्टं भवेत्। अतः अत्र तिङन्तप्रक्रिया अस्ति, सनाद्यन्तप्रक्रिया अस्ति, एवम् अन्ये विषयाः सन्ति। अतः तत्सर्वं न विवृणोमि, यतः पुनः यदा वयं तिङन्तादिकं पठामः तदा तस्य उदाहरणं प्राप्यते एव। एवञ्च स्थानिवद्भावविषये अत्र पदान्तस्य उदाहरणम् अत्रैव सन्धिप्रकरणे एव अस्ति। न पदान्त इति यत् पदमस्ति तस्य उदाहरणं सन्धिप्रकरणे एव अग्रे वर्तते। तत्र तस्य उदाहरणं चिन्तयामः। एवञ्च स्थानिवद्भावः इति विषयः अद्य उक्तः, सः कश्चन अत्यन्तं प्रधानः विषयः व्याकरणे। कदा स्थानिवत् आदेशः कदा स्थानिवत् भवति, कदा स्थानिवत् न भवति इति अयं निर्णयः अपेक्षितः। तेन तत्र सूत्रं कथं प्रवर्तते इति वयं निर्णयितुं शक्नुमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।